पादारविन्दशतकं 71 to 80 उपादिक्षत्ताक्ष्यं तव चरणनामा गुरुरसौ मरालानां शङ्के मसृणगतिलालित्य शरणौ अतस्ते निस्तन्द्रं नियतममुना सख्यपदवीं प्रपन्नं पाथोजं प्रतिदधति कामाक्षि कुतुकम् दधानै संसर्गं प्रकृतिमलिनैः षट्पदकुलैः त्रिजाधीशश्लाघां विधिषु विद्धद्भिर्मुकुलतां रजोमिश्रैः पद्मैर्नियतमपि कामाक्षिपदयोः विरोधस्ते युक्तो विषमशरवैरिप्रियतमे कवित्वश्रीमिश्रीकरणनिपुणौ रक्षणचनौ विपन्नानां श्रीमन्नलिनमश्रुणौ शोणकिरणौ मुनीन्द्राणामन्तः करणशरणौ मन्दसरणौ मनोज्ञौ कामाक्ष्यां दुरितहरणौ नौमि चरणौ परस्मात् सर्वस्मादपि च परयोर्मुक्तिकरयोः नखश्रीशुज्योत्स्नाकुलिततुलयोस्ताम्रतलयोः निलीये कामाक्ष्या निगमनुतयोर्नाकिनतयोः निरस्तप्रोन्मीलन् नलिनमदयोरेव पदयोः स्वभावादन्योन्यं किसलयमपीदं तव पदं मृदिं नाशोनिम्ना भगवति दधाते सदृशतां वने पूर्वस्ये च सततमवने किं तु जगतां परस्येत्तं भेदः स्फुरति हृदि कामाक्षि सुधियां कथं वाचालोऽपि प्रकटमणिमञ्जीरनिनदैः सदैवानन्दार्द्रान् विरजयति वाचं यमजनान् प्रकृत्या तेषोनच्छविरपि च कामाक्षि चरणो मनीषा नैर्मल्यं कथमिव नृणां मां सलयते चलतृष्णावीची परिचलनपर्याकुलतया मुहुर्भ्रान्तस्तान्तः परमशिववामाक्षि परवान् तितीर्षुः कामाक्षि प्रकरतरकर्माम्बुधिममुं कदाहं लप्स्येते चरणमणिसेतुं गिरिसुते विशुष्यन्त्यां प्रज्ञां सरिति दुरितग्रीष्मसमयं प्रभावेन क्षीणे सति मम मनक्केकिनीषु च त्वदीय कामाक्षि स्फुरितचरणाम्भोदमहिमां नभो मासाटोपं नगपतिसुते किं न कुरुते विनम्राणां चेतो भवनवलभीसीम्नि चरणं प्रदीपप्राकाश्यं दधति तव निर्धूततमसीम् असीमा कामाक्षि स्वयमलगुदुष्कर्मलहरीं
विगूर्णन्ति शान्तिं शलभपरिपाटीव भजते विराजन्ति शुक्तिर्नखकिरणमुक्ता मनिततेः विपत्पाथो राशौ तदिरपि नराणां प्रणमताम् त्वदीयः कामाक्षी ध्रुवमलगुवह्निर्भववने मुनीनां ज्ञानाग्नेः अरणिरयमङ्घ्रिर्विजयते।